प्रभूष्टात् परिषदीयम् अस्मिन् पवित्रे त्रिपुरा देशे रम्ये सुरम्ये प्रकृतिरमणीय वसनाञ्चले रममाणे केन्द्रीय संस्कृत विश्वविद्यालयस्य एकलव्य परिसरे समायोजिते महनीये रूपक महोत्सवे तत्र भवतां समेषां स्वागतं नन्दनं वन्दनम् अभिनन्दनम्। श्री सदाशिव परिसरस्य कुशलवाः वयम् अस्मिन् रूपक महोत्सवे हास्यरसामृत वर्षणेन सभासदाम् अनुरञ्जनं विधास्यामः। तत्रापि अस्मिन् असारे संसारे हास्येन रसेन प्रेक्ष्यावतां भवतां मनोरञ्जन विधाने सन्नद्धाः अस्मत् कुशलवाः।